జై గురుదత్త అందరికీ నమస్కారం అండి ఈరోజు నేను శ్రీ దత్తాత్రేయ స్వామివారి శ్రీ దత్త స్థవరాజ చదవబోతున్నాను శ్రీ దత్త స్థవరాజ చాలా మహిమాన్వితమైనదండి ఇది నేను ఎప్పుడు చదివినా కూడా నాకు స్వామివారైతే ఖచ్చితంగా స్వప్న దర్శనం ఇస్తారండి మీ అందరూ కూడా ఇది చదివి విని స్వామివారి అనుగ్రహం పొందాలని నేను కోరుకుంటూ స్థవరాజ చదువుతున్నాను కేవలం భక్తితో చదివితే మాత్రమేనండి స్వామివారిపై మనం పూర్తి లగ్నం మనసు లగ్నం చేసుకుని చదవాలి ఖచ్చితంగా అయితే స్వప్న దృశ్యం ఇస్తారండి మీకు కూడా ఈ స్థవరాజ చదివి స్వప్న దృశ్యస్తే నాకు కామెంట్ చేయండి జై గురుదత్త శ్రీ దత్త స్థవరాజ శ్రీశుక వాచ మహాదేవా మహాదేవా దేవదేవ మహేశ్వర దేవదేవస్తవం దివ్యం శ్రోతుమిచ్చామ్యహం ప్రభో दत्तस्य वद महात्म्यं देव दयानिदे दत्तात् परतरं नास्ति पुरा व्यासेन कीर्तितम् जगद्गुरुर्जगन्नातो गीयते नारदादिभिः तत्सर्वं ब्रूहि मे देवा करुणाकर शङ्करा श्रीमहादेव उवाचा शृणु दिव्यं व्यासपुत्रा गुह्यद्गुह्यतरं महत् यस्य स्मरणमात्रेण मुच्यते सर्वबन्धनात् दत्तं सनातनं ब्रह्म निर्विकारं निरञ्जनम् आदिदेवं निराकारं व्यक्तं गुणविवर्जितम् नामरूपक्रियातीतं निस्सङ्गं देववन्दितं नारायणं शिवं शुद्धं दृश्यदर्शनवन्दितं परेशं पार्वतीकान्तं भ्रमादीशं दिगम्बरं निर्मलो नित्यतृप्तात्मा नित्यानन्दो महेश्वरः ब्रह्मविष्णुशिवः साक्षात् गोविन्दो गतिदायकः पीताम्बरधरो देवो माधवमधुसुरः सेविता मृत्युञ्जयो महारुद्रः कार्तवीर्यवरप्रदः ओमित्येकाक्षरं बीजं क्षराक्षरपदं हरिं गया काशी कुरुक्षेत्रं प्रयागं गम्बदर्याश्रमम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् गौतमी जाह्नवी भीमा गण्डकी च सरस्वती सर्वं कृतं तेना दत्त इत्यक्षरद्वयं सरयूतुङ्गभद्रा च यमुना जलवाहिनी एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयं ताम्रपर्णी प्रणीता च गोमतीतापनाशिनी एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयं नर्मदासिन्धुकावेरी कृष्णवेणी तथैव च एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अवन्तिद्वारकामाया मल्लिनाथस्य दर्शन एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अयोध्या मधुरा काञ्ची रेणुकासेतुबन्धनं एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् द्वादश ज्योतिर्लिङ्गानि वाराहे पुष्करे तथा एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् ज्वालामुखी हिङ्गुला च सप्रशृङ्गा तथैव च एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अहोबिलं त्रिपतगां गङ्गासागरमेव च एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयं करवीरं महास्थानं रङ्गनाथस्तथैव च एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् शाकाम्बरी च मूकाम्बा कार्तिकस्वामिदर्शनं एतत् सर्वं कृतं तेना दत्त इत्यक्षरद्वयं एकादशी व्रतं चैव अष्टाङ्गं योगसाधनं एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयं व्रतं निष्ठातपोदानं सामगानं तथैव च एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयं मुक्तिक्षेत्रं च कामाक्षी तुलजासिद्धदेवता एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अन्न होमादिकं दानं मेदिन्याक्षगजो वृषः एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयं माघकार्तिकयोस्नानं संन्यासं ब्रह्मचर्यकं एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश्वमेधसहस्राणि मातापितृप्रकोषणं एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अमितं पोषणं पुण्यमुपकारं तथैव च एतत् कृतं तेन दत्त इत्यक्षरद्वयं जगन्नाथं च गोकर्णं पाण्डुरङ्गं तथैव च एतत् कृतं तेन दत्त इत्यक्षरद्वयं सर्वदेवा नमस्कारः सर्वयज्ञा प्रकीर्तिता कृतं तेन दत्त इत्यक्षरद्वयं षट्च णि पुराणानि अष्टव्याकरणानि च एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् सावित्रीं प्रणवं जप्वा चतुर्वेदांक्षपारदः एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयं कन्यादानानि पुण्यानि वानप्रस्थस्य पोषणम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयं वापी कूपतटाकानि काननारोहणानि च एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयम् अश् श्वत्तं तुलसीं दात्रीं सेवते यो नरः सदा एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयं शिवं विष्णुं गणेशं च शक्तिं सूर्यं च पूजनम् एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयं गोहत्यादिसहस्राणि ब्रह्महत्यास्तथैव च एतत् सर्वं कृतं तेन दत्त इत्यक्षरद्वयं स्वर्णस्तेयं दत्त इत्यक्षरद्वयं स्त्रीहत्यादिकृतं पापं सर्वपापेभ्यो दत्त इत्यक्षरद्वयं प्रायक्षित्तं कृतं तेन सर्वपापप्रणाशनं ब्रह्मत्वं लभते ज्ञानं दत्त इत्यक्षरद्वयं कलिदोषन् जपेदे श्रीगुरुं परमानन्दं दत्त इत्यक्षरद्वयं दत्त दत्ता इदं वाक्यं तारकं सर्व श्रद्धायुक्तो जपे नित्यं दत्त इत्यक्षरद्वयं केशवं माधवं विष्णुं गोविन्दं गोपतिं हरिं गुरूणां पठ्यते विद्वानेतः सर्वं शुभावहं निरञ्जनं निराकारं देवदेवं जनार्दनं मायायुक्तं जपे नित्यं पावनं सर्वदेहिनाम् आदिनाथं सुरश्रेष्ठं कृष्णं श्यामं जगद्गुरुं सिद्धराजं गुणातीतं रामं राजीवलोचनं नारायणं परं ब्रह्मा लक्ष्मीकान्तं परापरम् अप्रमेयं सुरानन्दं नमो दत्तं दिगम्बरं योगिराजो त्रिवरदः सुराध्यक्षो गुणान्तकः अनसूयात्मजो देवो देवतागतिदायकः गोपनीयः प्रयत्नेन अयं सुरमुनीश्वरः है समस्तर्षिभिः स्तुत्या महात्मभिः नारदेन सुरेन्द्रेण सनकादैर्महात्मभिः गौतमेन च गर्गेण व्यासेन कपिलेन च वासुदेवेन दक्षिणे अत्रिभार्गवमुद्गलैः वसिष्ठप्रमुखैस्वर्गैर्गीयते सर्वमादरात् विनायकेन रुद्रेण स्वामिना कार्तिकेण च मार्काण्डेयेन धौम्येन कीर्तितं स्तवमुत्तमं मरीचादिमुनीन्द्रक्षा शुककर्दमसप्तमयि अङ्गीराकृतपौलस्या भृगु कश्यप जैमिनिः गुरोस्तव मदीया नो विजयी सर्वदा भवेत् गुरुसायुज्यमाप्नोति गुरुनाम गुरोः परतरं नास्ति सत्यं सत्यं न संशयः गुरोपादोदकम्पीत्वा गुरोर्नाम सदा जपेत् तेऽपि सन्न्यासिनो ज्ञेया इतरे वेषदारिणः गङ्गाध्यासरितः सर्वा गुरुपादाम्बुजं सदा गुरुस्तवं न जानाति गुरुनाममुखेन हि पशुतुल्यं विजानीयात् सत्यं सत्यं महा मुने इदं स्तोत्रं महद्दिव्यं स्तवराजं मनोहरं पटान्नश्रवणाद्यानात् सर्वान् कामान अवाप्नुयात् इति श्रीरुद्रयामळे शुक ईश्वरसंवादे दत्तात्रेयस्तव सम्पूर्णम् ూలం గుర్తిహీ పూజామూలం గు మంత్ర మూలం గురో గు జై శ్రీ గురుదేవ దత్త మీరు కూడా భక్తితో ఈ స్తోత్రం వినండి లేక చదవండి దత్తాత్రేయ స్వామి వారి అనుగ్రహం ఆశిషులు పొందండి శ్రీ దత్త స్థవరాజ గారిని మీరు భక్తితో చదివినట్లయితే ఖచ్చితంగా స్వామి దర్శనమిస్తారు అలా మీరు చదివి మీకు దర్శనమిస్తే నాకు కామెంట్ చేయండి మా వీడియోస్ కానీ మీకు నచ్చినట్లయితే మా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి జై గురుదత్త సర్వం దత్తార్పణ వస్తు అవధూత చింతన శ్రీ గురుదేవ దత్త శ్రీపాదరాజం శరణం ప్రపద్య